प्रवृत्ति सा एव बुद्धिः अस्ति। तथापि मनसस्तु परा बुद्धिः इति वदति। वस्तुतः बुद्धिः मनसा परा नास्ति, तथापि वदति तथैव इन्द्रियेभ्यः परं मनः नास्ति। केवलं कः भेदः अस्ति? मनः अन्तःकरणम् इन्द्रियम् अस्ति। चक्षुरादीनि तु बहिरिन्द्रियाणि सन्ति इति मनसि निधाय तथा उक्तमस्ति। अतः वेदान्तरीत्यैव चिन्त्यते चेत् मनसा इन्द्रियत्वम् अनेन वचनेन आगच्छति। कथं धर्मराजा धुरीन्द्रेण अनेन वचनेन मनसा इन्द्रियत्वं निराकृतम्? मनसा इन्द्रियत्वं निराकृतं यदि काम संकल्प विचिकित्सा इत्यादि यदेव धी इत्यादि बुद्धि तत्र धी शब्देन अंतःकरण वृत्तेः उच्चारणम् इति व्याख्यातम्। ततो एते सर्वे मनसः एव अंतःकरणस्य एव धर्मः इति व्याख्यातं तत्र। अतः मनसस्तु परा बुद्धिः नास्ति, तथापि वदति तथैव इन्द्रियेभ्यः परं मनः नास्ति, तथापि किमर्थं तेन प्रमाणेन साधितं? मनः न इन्द्रियं यतः तत्र उच्यते इन्द्रियेभ्यः परा हि अर्थः अर्थेभ्यश्च परं मनः। अतएव एतद्दृष्ट्या तयोर्भिन्नत्वं तैः प्रतिपादितम्। तर्कस्य अवकाशः अस्ति, तत्तु वादविवादावसरे आलोचनीयं। कथं पुनश्च अपरः कोऽपि प्रश्नः अपरः कोऽपि प्रश्नो भवति यतः समदमादि साधन सम्पत् इति यत्र उच्यते तत्र तमो नाम बहिरेन्द्रिय निग्रह, समस्तु अन्तरेन्द्रिय निग्रह। किमिदम् अन्तरेन्द्रियं? मन एव। तत्र तर्कस्य अवकाशः अस्ति एव इति साधुक्तम् अत्र भवता। इति यदा अन्तरेन्द्रिय निग्रहो भवति तदा प्रकारान्तरेण मनसो अन्तरेन्द्रियत्वं स्वीकृतं भवति। किन्तु तत्र मनसो इन्द्रियत्वं निराक्रियते मन्ये अनेन कारणेन। तस्य हेतुस्तत्र अयं यतो ब्रह्माकार अन्तःकरणवृत्ति व्याख्यानकाले यदि मनसो इन्द्रियत्वम् अन्तःकरणस्य इन्द्रियत्वं स्वीक्रियते तदा शंका भवति ब्रह्म इन्द्रियगम्यम् इन्द्रियग्राह्यम्। तस्य निराकरणाय तस्य अपाकरणाय प्रथमतः एव अन्तःकरणस्य इन्द्रियत्वं निराकृतम्। अन्यतस्तु प्रकारान्तरेण अन्तरिन्द्रिय निग्रह सम इत्यादिकस्य वचनस्य व्याख्यानं कथं स्यात्? किन्तु ब्रह्माकार अन्तःकरणवृत्तिर्भवति तदन्तःकरणं यदि इन्द्रियं तदा ब्रह्म इन्द्रियगम्यं भवति, इन्द्रियग्राह्यं भवति। पुनश्च श्रुतिवाक्यं न मनसा मनुते। ततश्च त्वयि अद्वैतभिः एवं व्याख्यातं न मनसा मनुते अन्यत्र उच्यते मनसैवानुद्रष्टव्यम्। तदा ते वदन्ति मनसैवानुद्रष्टव्यम् इति ब्रह्माकार अन्तःकरणवृत्तिर्तत्त्व बोधनीया। धन्यवादः। मनसः बुद्धिः परा चेत् मनः बुद्धिरेव न तु भिन्ना, तर्हि इन्द्रियेभ्यः पराः अर्थाः, तर्हि इन्द्रियाणाम् अर्थानामपि ऐक्यं भवतु तेनैव नियमेन तत्तु न स्वीक्रियते। तस्मात् तया एव युक्त्या इन्द्रियं मनः इति स्वीकर्तुं न शक्यते। एते भारत्रयं भिन्नेन पदेन उच्चारितम्, अतएव ते अवश्यमेव भिन्नत्वं धारयन्ति। स्वामिभिः आचार्यया च सुष्ठु एव प्रोक्तम्। अत्रैव अन्यदपि वचः विवक्षुः योजयामि, ताभ्यां यदुक्तं तत्रैव अन्यदपि योजयामि। भाष्यकाराणां तत्र हेतुत्रयं प्रदर्शितमस्ति। इन्द्रियेभ्यः पराः अर्थेभ्यश्च परं मनः इत्यादिषु सूक्ष्मत्वं, महत्त्वं, प्रत्यगात्मत्वम् इति हेतुत्रयं प्रदर्शितम्। मनसः बुद्धिः परा इत्यत्र वस्तुतः यद्यपि महाभागेन प्रोक्तं तथा भेदः प्रकल्पयितुं न शक्यते, तथापि आचार्य भगवत्पादः भाष्यकारः लिखति तदपेक्षया एतत् प्रत्यक्चैतन्यम् इति धिया तस्य परत्वं वक्तव्यं कथञ्चित् इति उक्तम्। एतत् केवलं महोदयया यदुक्तं तत्र योज्यते। अस्मिन्नेव विषये किञ्चित् योजयितुम् इच्छामि। अविरोधं पश्यामः वेदान्तिनः। यतः इदमेव वाक्यमाश्रित्य ब्रह्मसूत्रमेकम् अधिकरणमस्ति। तत्र
तत्र भाष्यकाराः एवम् अभिप्रयन्ति वस्तुतः अत्र इन्द्रियात् मनः अर्थः अर्थतः मनः मनसः बुद्धिः परा इति वक्तव्ये नास्ति तात्पर्यमन्त्रस्य आत्मा परः सर्वस्मात् इति तत्र तात्पर्यमिति भाष्य तदर्थं तदेकम् अधिकरणमेव आरचितमस्ति इति एकं। द्वितीयं तु इन्द्रियमपि मनः इति स्वीकर्तुं शक्यं, नैव विरोधः। भामती प्रस्थानदिशा विवरणप्रस्थानं यदि आश्रीयते तर्हि तत्र कश्चित् विरोधः। तत्र विवरणकाराणामपि अयमाशयः अर्थः बाह्यविषयं प्रपञ्चयति इति कारणादेव तदिन्द्रियम्, आन्तरं विषयं प्रकाशयति इत्यत्र गौणरूपेण इन्द्रियम् इति व्यवहारः भवतु इति विवरणकारस्यापि मतमस्ति। नैयायिकाः एवम् एकैकं वाक्यमिति उद्ध्रियते, नैयायिकाः अपि वदन्ति आत्मा मनसा संयुज्यते मनः इन्द्रियेण ततः प्रत्यक्षमिति नैयायिकाः अपि स्वयं वदन्ति। तत्र भेदेन खलु व्यपदेशः कृतः तैरपि। इत्येवं रूपेण तत्र प्रस्थानद्वय आश्रयणेन समाधानं देयम्। बालानां कृते किञ्चित् योजयामि। अनुमितिस्थले अद्वैतभिः विशेषतः विवरणमार्गे कथं व्याख्यानं भवति। पर्वतो वह्निमान् धूमात् इति तत्र न भवतां कृते बालानां कृते वदामि इति पर्वतांशे प्रत्यक्षत्वं यत पर्वताकार अन्तःकरणवृत्तिर्भवति यत चक्षुरादि द्वारा तैजसम् अन्तःकरणं पर्वतपर्यन्तं गच्छति पर्वताकारेण परिणमते च। अतएव पर्वताकार अन्तःकरणवृत्ति भवति किन्तु वह्न्याकार अन्तःकरणवृत्तिर् न भवति। अतएव अद्वैतनये पर्वतांशे प्रत्यक्षत्वं वह्न्यांशे केवलम् अनुमितिज्ञानम् इति। मनसः इन्द्रियत्वं निराकृतमस्ति। मनसः इन्द्रियत्वं निराकृतमस्ति। तर्हि श्रीमद्भगवद्गीतायां पुनः भगवदुच्यते इन्द्रियाणां मनश्चास्मि। अत्र कथं व्याख्या भवति? तत्र अस्ति किन्तु अत्र कथं व्याख्या भवति? यदि मनः इन्द्रियं न स्यात् तर्हि कथम् इन्द्रियाणां मनश्चास्मि? तत्तु भगवद्गीता वचनं परं धर्मराजाध्वर इन्द्रेण तन्न स्वीकृतम्। एतत् व्याख्यातं यत् मनः अन्तःकरणमिति स्वीकृतम् एवं अन्तःकरण वृत्ति व्याख्यानार्थम् एव ततः पूर्वम् एतावत् सर्वं व्याख्यायते। श्रोतृवृन्दात् यदि कश्चन प्रश्नः स्यात् अष्टादश ऋतुजाः सन्ति। तत्र मुण्डकोपनिषदि अस्ति यत् प्रवाहेते अष्टादश। तत्र अष्टादश संख्यात्पुराणाय यजमानस्य भार्यां स्वीकरोति। अत्र केवलं पञ्चत्व संख्या पुराणाय केवलं यजमानं स्वीकरोति, तस्य भार्यां कथं न स्वीकरोति इति षट् संख्या भविष्यति। पुनश्च येन उक्तम् इन्द्रियाणां मनश्चास्मि, तत्र भगवद्गीता वचने केवलम् अद्वैतवादः तत्र प्रकटितः इत्यपि न। सन्तु कुमारस्य अयं प्रश्नः आसीत्। यजमानः यजमानपत्नी तौ मिलित्वा षट्सङ्ख्याकत्वं भवति खलु इति कश्चित् छात्रः पृष्टवान्।
ब्राह्मण वचनम उद्धृतम प्रथम पत्न्यानां ग्रहणम एतत् तु प्रसंगान्तरम् यजमान पत्नी तत्र उपेक्षिता वा न वा इति ब्राह्मणां वचनानाम् आलोचने प्रसंगस्तु भिन्न एकस्य द्रव्य प्रकारस्य संख्या पूरणाय भिन्न प्रकारस्य द्रव्यस्य ग्रहणम् इति सिद्धति वा न वा इति तत्र मूल विषय तत्र विषयान्तरं न गन्तव्यम् यजमान पत्नी कथं न गृहीता इति तु विषयान्तरम् तत्र शास्त्रवचनं तु इडां भक्षयन्ति यजमानो पञ्चमा तत्र लेट् लकार भक्षयन्ति इति पदे श्रुत्या मनसः सावयवत्वम् अस्माभिः अवगतमस्ति अद्वैतवेदान्ते यद्यत् सावयवं तत्तत् दृश्यं खलु परन्तु मनस्तु न दृश्यते खलु इति प्रथमः प्रश्नः द्वितीयस्तावत् अखण्डाकार अन्तःकरणवृत्तिरुदिते सति ब्रह्मज्ञानं सम्भवति अखण्डाकार अन्तःकरणवृत्तिः इत्यत्र अन्तःकरणत्वं निवेशितमस्ति अन्तःकरणत्वं च सावयवत्वं सावयवेभ्यः निरवयवं ब्रह्मज्ञानं कथम् उत्पद्यते सावयवेभ्यः सावयवम् एव उत्पद्यते खलु ज्ञानं न उत्पद्यते अन्तःकरणवृत्त्या केवलम् आवरणध्वंसः भवति तत्र स्वप्रकाशस्तु सर्वदा तत्र अस्ति एव स्वप्रकाशात्मा कथं तस्य प्रकाशनं न भवति तत्र अज्ञानस्य आवरणं भवति तस्य अज्ञानस्य विक्षेपशक्त्या तत्र अधस्तानां वस्तूनां आभासश्च भवति वृत्त्या तु प्रकाशनं न भवति आवरणध्वंसो भवति ब्रह्मस्वप्रकाशं तत्र सर्वत्रैव विद्यमानम् तर्हि आदौ यः प्रश्नः अस्ति यत् सावयवत्वे सति तद् दृश्यं खलु मनस्तु न दृश्यते वस्तु न दृष्टिगोचरं भवति यथा सर्वं सावयवं वस्तु न दृष्टिगोचरं यथा एकम् उदाहरणं दीयताम् समयः अवश्यं वेदांत परिपाटीं तु अहं न जानामि वेदांत परिपाटीं न जानामि किन्तु तस्य जिज्ञासा शमनाय त्रिदिव द्विअणुकं वर्तते तत्तु सावयवं किन्तु तत् इन्द्रियगोचरं नास्ति द्विअणुकम् एवं खलु अतः यद्यत् सावयवं तत्तत् इन्द्रियगोचरम् इति नियमः प्रायः नास्ति इति अहं चिन्तयामि अनन्तरं विद्वांसप्रमाणम् एवं त्रिअणुकं पंच नाम चतुरणुकं यावत् महद्द्रव्यं यावत् न आरभ्यते तावत् तु न दृग्गोचरं भवति अतः चतुरणुकपर्यन्तमपि दृष्टिगोचरं न स्यात् आकाशदिक्कालादीनामपि एवमेव एवं अत्र इदं प्रथमं सत्रम् अवसितं समाप्तिमेति तत्र एकं श्लोकं स्मरामि तमांसि ध्वंसन्ते परिणमति भूयान् उपशमः तमांसि ध्वंसन्ते अज्ञानान्धकारस्य निवृत्तिर्भवति उपशमः शान्तिः भवति सकृत् संवादे अपि प्रथते इह च अमुत्र च फलम् अथ प्रत्यासंगः सत्संगः इत्युच्यते प्रत्यासंगः कमपि महिमानं वितनुते प्रसन्नानां वाचः फलम् अपरिमेयं प्रसुवते एवं प्रसन्नाः आचार्याः एतेषां वचोभिः अस्माकम् अपरिमेयमेव फलं लब्धम् इति सर्वे अनुभवन्ति किमर्थमिदं काव्यं कृतम् इत्युक्ते एतावत्पर्यन्तं शास्त्रम् आलोच्यते कदाचित् अस्माकं निद्रा अपि आगच्छेत् अतः काव्येन हन्यते शास्त्रम् इति वर्तते अतः काव्यम् उद्धृतं पुनः काव्यमपि गीतेन हन्यते अतः महाराजपादाः यादवेन्द्रानन्द महाराजस्वामिनः एते सम्प्रति भगवत्परकं भजनमेकं प्रस्तुवन्ति।
पर्याप्तम् आलोचनम् अभवत्। इदानीं भजनं शृणोतु। सम्यक् भवति न वा न जानामि, पश्यामः। खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे, खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे, खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे। हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, सोऽहमिति। हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, हम ससोऽहम्, सोऽहमिति। खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे। परमात्माहं परिपूर्णोऽहं, परमात्माहं परिपूर्णोऽहं, ब्रह्मैवाहमहं ब्रह्मेति। परमात्माहं परिपूर्णोऽहं, परमात्माहं परिपूर्णोऽहं, ब्रह्मैवाहमहं ब्रह्मेति। खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे। वक्रतुण्डदेवाघ्राणे, वक्रतुण्डदेवाघ्राणे, पञ्चविध प्राणोपधाने। खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे। शतस्पर्शसाधिकमात्रे, शतस्पर्शसाधिकमात्रे, साप्तराजसकामसमेत्रे। खेलति ब्रह्माण्डे भगवान्, खेलति ब्रह्माण्डे। योगिमनश्चित्तान्तावे,
अत्रैव अवसिकम् इदं सत्रं वक्ता वक्तॄन् तथा प्रश्नकर्तॄन् श्रोतॄन् च साधुवादैर्भूषयामः। एतत् परं द्वितीयं सत्रम् आरभ्यते। एतदर्थमहं महाराजं प्रार्थयामि। अस्मिन् सत्रे त्रयः वक्तारः भविष्यन्ति। तत्र प्रथमः भवति वेदतत्त्वानन्द महाराजः। रामकृष्णमठ विवेकानंद वेदविद्यालयस्य अध्यक्षः महाराजः प्रार्थ्यते आसनम् अलङ्करोतु इति। एवं सौभिक विश्वास महाभागः झाड़ग्राम राज कॉलेज इति महाविद्यालयात् सः अपि प्रार्थ्यते अत्र मञ्चम् आगच्छतु इति। अत्र अस्मिन् सत्रे प्रश्नकर्तृत्वेन अहम् आमन्त्रयामि प्रोफेसर रत्नावसु महोदयां तथा निखिलेश चक्रवर्ती महोदयान्। कृपया ते अपि मञ्चं समारोहन्तु इति। ओम नमः श्री यतिराजाय विवेकानंद सूरये
सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे। मंचे विराजमानाः मान्याः वक्तारः, श्रद्धेयाः परीक्षकाः प्रश्नकर्तारः, सम्मुखे उपस्थिताः स्वामिनः, अध्यापकाः, छात्राश्च। वेदान्तस्य अस्यां गोष्ठ्यां संस्कृतस्य संवर्धनार्थं वेदान्तस्य तत्त्वानि इति मुख्यः विषयः। तन्मध्ये मदीयांशः यत् पुरुषार्थचतुष्टयमस्ति तत्र मोक्षः एव परमः कथमिति। अत्र संस्कृतस्य संवर्धनं वेदान्तश्च वेदान्तस्य तत्त्वानि इति मिलितः कश्चित् विषयः। तस्मात् मदीये भाषणेपि तादृशांशाः अवश्यं योजनीयाः। अपि च वेदान्तः इति पदेन न केवलम् अद्वैतवेदान्तः अपि सर्वेपि मान्याः अन्ये केपि विशिष्टाद्वैतादयः वेदान्तः सर्वे ग्राह्याः भवन्ति। तस्मात् केवलं विशिष्टाद्वैतवेदान्तपरमेव इदं सत्रम् अथवा इयं गोष्ठी इति तु न। वयं सर्वेपि जगति प्राचीनकालेपि सम्प्रत्यपि भविष्यत्कालेपि सुखमेव कामयामहे। सुखभिन्नं न कोऽपि किमपि कामयति। एवं सति सुखलाभस्य उपायान्वेषणं वयं कुर्मः। सुखेच्छा भवति, सुखेच्छाधीना एव अन्येच्छा भवति। सुखं येन मार्गेण लब्धुं शक्यं तादृशमार्गाः उपायाः कदाचित् साक्षात् ज्ञाताः भवन्ति, कदाचित् केनचित् शास्त्रेण ते एव उपायाः अस्माभिः अनुसन्धेयाः भवन्ति। ये उपायाः साक्षात् प्रत्यक्षेण अनुमित्या वा लब्धुं न शक्यन्ते। अतः एव प्रत्यक्षेण अनुमित्या वा यस्तु उपायेन बुध्यते येनं विदन्ति वेदेन तेन वेदस्य वेदता। वेदस्य वयम् उपादेयत्वम् अङ्गीकुर्मः तावदेव यावत् सुखदातृत्वम् अथवा सुखोपायसूचकत्वं तस्मिन् अस्ति। अपि च दुःखपरिहारस्यापि उपायाः तत्र सन्ति। इष्टप्राप्तिः अनिष्टपरिहारश्च वेदोक्तोपायैः सम्भवति इति हेतोः वयं वेदं स्वीकुर्मः। यदि विपरीतं स्यात्, अनिष्टप्राप्तिः अपि च इष्टपरिहारः यदि वेदोक्तेन उपायेन स्यात्, तादृशः जनः मन्ये दुर्लभः एव यत् केवलं वेदे श्रद्धा सम्पन्नः सन् वेदोपायं कुर्यात्। अतः वेदस्य अङ्गीकारस्यापि प्रधानं कारणं सुखोपायः तत्र निर्दिष्टः वर्तते। परन्तु सुखोपायानां ज्ञानार्थं वेदस्य अनुसन्धानस्य वा का आवश्यकता? वयं साक्षात् इन्द्रियप्रयोगेण जनानाम् अनुभवेन च जानीमः एवं क्रियते चेत् सुखं भवति। अपि च तदस्माभिः अनुभूयते। अतः सुखानुसन्धानार्थं सुखोपायानुसन्धानार्थं वेदस्य उपादेयता अथवा अलौकिकानाम् उपायानाम् उपादेयता कुतः आयाति इत्यपि प्रश्नः समुदेति। तदर्थं सुखस्य विभाजनम् आवश्यकं भवति। सुखस्य प्रकाराः कर्तव्याः भवन्ति। सुखस्य प्रकाराः अपि हेतुपुरस्सरमेव कर्तव्याः भवन्ति।
यदपि इंद्रियजन्यं सुखं तदल्पम अनित्यं भवति। एवमेव सुखेषु रममाणाः जनाः यदि जन्म जन्मांतरं स्वीकुर्मः अत्यन्तं मटेरियलिस्टिक इहलोकवादी जनानां दृष्ट्या तो जन्मांतर स्वीकरणं कठिनं, तद्दृष्ट्या यदि कथञ्चित् वयं प्रेरयामः जन्मान्तरं स्वीकुर्मः तर्हि जन्मजन्मान्तरेषु सुखानुभवद्वारा जनाः यदल्पं सुखम् अनित्यं सुखं ततः विरक्ताः भवन्ति। यतोहि यत् साधनेन लभ्यते तदनित्यमेव अस्ति। अनित्यत्वं सुखे इति हेतोः कुत्रचित् नित्यत्वम् अस्ति वा इति उपायानुसन्धानम् आवश्यकं भवति। तादृशः नित्यसुखदानस्य उपायः कोऽपि प्रत्यक्षेण अनुमित्या वा न सिद्ध्यति इति हेतोः अवश्यं शास्त्रमेव अनुसन्धेयं भवति। तादृशः नित्यसुखदायकः कोऽपि उपायः जगति एतावता न श्रूयते। अतः शास्त्रम् उपादेयं भवति। शास्त्रस्य उपादेयता अस्ति इति हेतोः संस्कृतमपि उपादेयं भवति। यतोहि ऋषिभिः शास्त्राणि संस्कृतभाषया उक्तानि सन्ति। शास्त्राणां व्याख्यानादिकं शास्त्रानुगुणं व्याख्यानादिकं यत् किमपि वर्तते बाहुल्येन संस्कृतेन वर्तते। अपि च संस्कृतभाषायां सुखोपायानां यथायथं ज्ञानं भवतु इति हेतोः सर्वाः प्रक्रियाः सुष्ठु निर्मिताः सन्ति। यथा एकं विषयं पश्यामः प्रमाणमिति। मया पाश्चात्य तत्त्वज्ञानं तु न पठितं, तस्मात् तत्र का स्थितिः वर्तते प्रमाणविषये इति वक्तुम् अहं न प्रभवामि। परन्तु भारते आस्तिकदर्शनेषु नास्तिकेषु वा प्रमाणचर्चा संस्कृते वर्तते। संस्कृत भिन्नासु भाषासु कुत्रापि तादृशी प्रमाणचर्चा नास्ति। ज्ञानं कथं भवति इति इदानीन्तनीयः वैज्ञानिकोऽपि न जानाति। तस्य स्वकीया काचित् विशिष्टा प्रक्रिया वर्तते। यदि तां प्रक्रियाम् अथवा विज्ञानस्य तां शाखां स पठेत् तर्हि जानीयात्। परन्तु अन्यः वैज्ञानिकोऽपि ज्ञानोत्पत्तिक्रमं न जानाति, प्रमाणं न जानाति। तादृशः जनाः शास्त्रखण्डने रताः भवन्ति। चित्रमेतत् भवतु। अतः एतादृशाः उपायाः संस्कृते एव निर्दिष्टाः सन्ति आबहो कालात्। तत्र नैकानि मतानि आगतानि गतानि च। अद्यापि खण्डनं मण्डनं च प्रचलति। आचार्यैः प्रश्नः कृतः, केनचित् उत्तरं दत्तं, तत्र परिष्कारः भवति। एवं रूपेण वयं यथा मोबाइल इत्यादि मध्ये वदामः लेटेस्ट् वर्जन्, तादृशं वयम् अत्र अधुना प्राप्नुमः। अतः एव आचार्यपरम्परायाः स्मरणं सशब्दं प्रणामादिकं वयं कुर्मः। एवं सुखस्य उपायाः सम्यक् ज्ञाताः चेदेव सम्यक् प्रवृत्तिः भवति, सम्यक् सुखलाभश्च स्यात्। अतः संस्कृतस्यापि उपादेयता वर्तते। वयमिदं स्पष्टं जानीमः, सम्प्रति समाजे संस्कृतस्य प्रचाराभावात् अथवा प्रचारलाघवात् सामान्याः अपि च बोद्धुं शक्ताः अपि संस्कृतं न जानन्ति इति हेतोः धर्मविषये अथवा सुखोपायविषये भ्रान्ताः सन्ति। यत्किमपि कुर्वन्ति संस्कृतस्य अज्ञानमेव अत्र कारणं भवति। अतः संस्कृतम् अवश्यं पठनीयं भवति। संस्कृतेन एतेषाम् उपायानां यथायथं ज्ञानं सम्भवति। एते उपायाः यथा विषयः यत्र आरब्धः तत्र विभाजनस्य विषयः उक्तः। सुखं द्वेधा विभाजनीयं भवति, नित्यम् अनित्यं च। नित्यसुखस्य ज्ञानं शास्त्रादेव भवति, अनित्यसुखस्य ज्ञानं शास्त्रात् अपि भवति, प्रत्यक्षेण अनुमित्या वा अपि भवति।
अनित्यस्य ज्ञानं शास्त्रात् कुत्र भवति इति चेत् स्वर्गकामो यजेत इत्यादि वचनानि सन्ति। स्वर्गः सुखात्मकः, स्वर्गप्राप्तेः उपायः यागादि। तस्मात् एतादृशानां सुखानामपि ज्ञानं शास्त्रात् भवति, उपायानामपि ज्ञानं शास्त्रात् भवति। परन्तु वयं रसगोलकादिकं यदा भक्षयामः तादृशानाम् उपायानां शास्त्रात् ज्ञानस्य आवश्यकता नास्ति, रागतः एव प्राप्तिः तत्र भवति। अतः सुखस्य नित्यसुखस्य ज्ञानं शास्त्रात्, उपायानामपि ज्ञानं तस्मात् शास्त्रादेव भवति। अनित्यं यत् सुखं तत्रापि सुखस्य ज्ञानं शास्त्रात् भवति, साक्षात् वा भवति। यस्य सुखस्य ज्ञानं शास्त्रात् भवति तस्य उपायस्यापि ज्ञानं शास्त्रात् एव। इत्थं सुखस्य द्वेधा विभाजनं क्रियते चेत् सौकर्यं भवति। सोपाधिकं सुखं, निरुपाधिकं सुखम् इत्यपि वयं वक्तुं शक्नुमः। इन्द्रियातीतं सुखम्, इन्द्रियगतं सुखम् इत्यपि वक्तुं शक्नुमः। इन्द्रियगतं सुखं तस्य नैके प्रकाराः विद्वद्भिः क्रियन्ते, परन्तु सुखं सुखमेव, सुखत्वावच्छिन्नम् एकमेव। तत्र प्रकारत्वेन केवलं किंजन्यं सुखम् इत्येव योज्यते, परन्तु सुखं तु सुखं, सुखत्वेन भेदः नास्ति। कदाचित् स्वर्गात्मकं सुखम् इति वदन्ति, कदाचित् केनचित् विशिष्टेन इन्द्रियेण अथवा कैश्चित् इन्द्रियैः सुखम् इत्यादिकं वदन्ति। सुखे भेदाः किंजन्यं सुखम् इति हेतोः क्रियन्ते। एवं जनानां प्रवृत्तिं दृष्ट्वा मनीषिभिः पुरुषार्थचतुष्टयं स्थापितं। सर्वेपि हि सुखार्थं प्रवर्तन्ते, अतः इन्द्रियातीतं सुखं मोक्षः, इन्द्रियगतं सुखं तत्र भागत्रयं कृतम्। कामः, धर्मः, अर्थः इति। तस्मात् क्रमशः इति वदामः धर्मार्थ काम मोक्षः चत्वारः पुरुषार्थाः। पुरुषार्थाः इति पदे अर्थशब्दस्य यः अर्थः वर्तते स एव अर्थः। धर्म अर्थ इति यः अर्थः तत्र नास्ति, भिन्नः अर्थः। पुरुषः यदिच्छति तत् स अर्थः। किमिच्छति? सुखम् एव इच्छति। यदि सुखं स्यात् तर्हि सुखोपायम् इच्छति, यदि सुखं न स्यात् तर्हि उपायं नेच्छति। सुखोपायः इति हेतोः एव उपाये इच्छा जायते इति स्पष्टम्। रसगोलकभक्षणेन यदि सुखं स्यात् तर्हि रसगोलकलाभे प्रवृत्तिः भवति, लाभोपायः चिन्त्यते। यदि धनवेन क्रेतुं शक्नुमः तर्हि धनसंग्रहार्थं प्रवृत्तिः भवति। यदि आपणिकस्य परिचयेन एव रसगोलकलाभः स्यात् तर्हि परिचये प्रवृत्तिः भवति, धनसंग्रहे प्रवृत्तिः न भवति। अतः उपायाः केवलं सुखेच्छातः एव अस्माभिः अनुसन्धीयन्ते, न तु केवलम् उपायार्थम् उपायः। तस्मात् उपायाः न पुरुषार्थाः, वस्तुतः सुखम् एव पुरुषार्थः। अत्र यदि सुखम् एव पुरुषार्थः तर्हि इन्द्रियातीतं सुखम्, इन्द्रियगतं सुखम् इति पुरुषार्थद्वयमेव भवतु इत्यपि सम्प्रदायः वर्तते। इन्द्रियगतं सुखम्, इन्द्रियातीतं सुखम् अथवा मोक्षः अथवा अभ्युदयः, निःश्रेयसः इत्यपि विभाजनं बहुत्र वर्तते। तथापि स्पष्टतायै धर्मः, अर्थः, कामः, मोक्षः इति चतुर्धा विभाजनं कृतमस्ति। धर्मपदेन किं बोद्धव्यं? यतोहि पुरुषार्थचतुष्टयं तत्र मोक्षः परमः, तर्हि इदं चतुष्टयं किम् इति स्वरूपज्ञानं किञ्चित् आवश्यकम्। तस्मात् धर्मः कः इति चेत् धर्मः यागादिः इत्येव।
बहुत्र बहुविधानि व्याख्यानानि सन्ति। विदुषां भिन्नानि मतानि अत्र सन्ति एव। यथा न्याये वेदविहितकर्मजन्यः धर्मः स च आत्मविशेषगुणः इति वदन्ति। आत्मनि समवायेन तिष्ठति। अर्हताः अथवा जैनाः तेषां मते यथा न्यायने परमाणवः भवन्ति तथा तेषां पुद्गलाः भवन्ति। पुद्गलाः एव धर्माः इत्यपि वदन्ति। एवं रूपेण धर्मविषये नैकानि मतानि सन्ति। अत्र अस्मिन् प्रसङ्गे धर्मार्थकाममोक्षेषु धर्मपदेन अत्रापि धर्मपदेन बहूनां ग्रहणं केचित् कुर्वन्ति। यद्यपि धर्मशब्दस्य अत्र तथा अर्थः न गृह्यन्ते, अन्यत्र गृह्यन्ते इति भिन्नं, परन्तु पुरुषार्थचतुष्टये अपि धर्मशब्देन केचित् वेदविहितकर्मजन्यः धर्मः इत्यपि प्रतिपादयितुम् इच्छन्ति। कथं यागादिरेव धर्मः इति चेत् वेदवचनं यथा पुरुषसूक्ते वर्तते, तानि धर्माणि प्रथमानि आसन् यज्ञेन यज्ञमयजन्त देवाः, तानि धर्माणि। तर्हि यज्ञः एव धर्मः इति व्याख्यायते। परन्तु यज्ञः यदि धर्मः, कथं पुरुषार्थः? यज्ञः न सुखं खलु? सत्यं, यज्ञः न सुखं। यज्ञः सुखोपायः। सुखं कथं भवति? सर्वतंत्र स्वीकृतिः सुखं इन्द्रियगतं सुखं पुण्यात् भवति। इन्द्रियातीतं सुखं पुण्यात् नैव भवति। इन्द्रियगतं सुखं पुण्यादेव। पुण्यमस्ति चेत् सुखं। पुण्यलाभस्य उपायः कः? यागादिः। तस्मात् पुण्यस्य अत्र धर्मपदेन ग्रहणं न क्रियते, अदृष्टपदेन ग्रहणं क्रियते। तस्मात् यागादिः क्रियते चेत् अदृष्टं स्यात्, अदृष्टात् सुखं स्यात्। अदृष्टं विना सुखोत्पत्तिः नैव अङ्गीक्रियते। अतः अदृष्टजननार्थं यागः इति हेतोः यागस्य उपादेयता वर्तते। तस्मात् यागः यागादिः गौणः पुरुषार्थः उच्यते, न तु मुख्यः। मुख्यः पुरुषार्थः कामः मोक्षश्च। द्वितीयः धर्मः अर्थः। अर्थपदेन धनादिः अथवा सुखसामग्री अङ्गीक्रियते। अर्थशब्देन सुखसामग्री इति धनं, सम्पत्तिः, वित्तं यद्वा सुखसामग्री इति सामान्यतः वक्तुं शक्नुमः। सुखसामग्री कथं सुखं भवति? सुखजनिका सामग्री इति हेतोः उपादेयता वर्तते। तस्मात् अर्थशब्देन सुखसामग्री एव अत्र गृह्यते। अत्र अधिकविस्तरस्य आवश्यकता नास्ति, परन्तु सामान्यतः बहुभ्रान्तिः भवति। धर्मः अर्थः, धर्मः अपि साक्षात् सुखं नास्ति, अर्थः अपि सुखं नास्ति। यदि अर्थं विना धर्मं विना सुखोत्पत्तिः स्यात्, कः वा धर्मानुसरणं कुर्यात्, कः वा अर्थार्जने रतः भवेत्। परन्तु एतेषां सुखजनकत्वम् अवश्यं वर्तते इति हेतोः एतेषाम् अङ्गीकारः, परन्तु गौणत्वेन पुरुषार्थत्वं, न तु मुख्यत्वेन। मुख्यत्वेन प्रतिपादनस्य काचित् शैली वर्तते। अहम् एकं मार्गम् अवलम्ब्य प्रतिपादयामि। कामः अस्मिन् पदे किञ्चित् समस्या। अत्र कामशब्दस्य अर्थः सुखम् इत्येव, इन्द्रियगतं सुखं। येन केनापि इन्द्रियेण यत् सुखं भवति, इन्द्रियगतं सुखं, तत् कामपदवाच्यम् अत्र ग्राह्यं भवति। अन्यथा मोक्षः इन्द्रियातीतं सुखं, निरुपाधिकं सुखं, इन्द्रियगतं सुखं वर्तते,
तस्य यदि सम्पूर्णस्यापि कामपदेन ग्रहणं न कुर्मः तर्हि कस्यचित् विशिष्टस्यैव ग्रहणं कुर्मः चेत् अवशिष्टस्य सुखस्य का गतिः इति प्रश्नः उदेति, तस्य ग्रहणं कर्तव्यं न वा? अतः कामपदेन सुख इन्द्रियगत सुख सामान्यम् अत्र अनिवार्यतया ग्राह्यं भवति। कामपदेन इच्छा न ग्राह्या। इच्छा कुतो न ग्राह्या? इच्छा पुरुषार्थः भवितुं नार्हति। इच्छायाः पुरुषार्थत्वं नास्ति इत्यस्य तात्पर्यं मम इच्छा भवतु, अपरस्य इच्छा भवतु इति तत्र कः पुरुषार्थः वर्तते? अपि च तादृश इच्छया मम को लाभः? केवलम् इच्छा जायते, केवलम् इच्छा जायते इत्यनेन सुखं कस्यापि नोत्पद्यते। अतः अत्र कामः नैव इच्छा इत्यर्थः कामपदेन नैव क्रियते। तस्मात् इदं स्पष्टं कामशब्देन अत्र सुखमेव ग्राह्यम्। मोक्षः अतीन्द्रियं सुखं, निरीन्द्रियं सुखम् अथवा निरुपाधिकं सुखम् इति हेतोः स्वर्गः, यतोहि किमपि शरीरम् आवश्यकं स्वर्गे। यदि स्वर्गे लभ्यमानस्य सुखस्य अथवा स्वर्गात्मकसुखस्य इन्द्रियलभ्यत्वम् अङ्गीकुर्मः तर्हि स्वर्गोऽपि कामे एव अंतर्भवति, न तु मोक्षे। परन्तु पूर्वमीमांसकानां मते मोक्षः स्वर्गलाभात्मकः। तस्मात् तेषाम् अत्र मतभेदः स्यात्। अपि च केषुचित् दर्शनेषु यत्र कुत्रापि लोकं गच्छन्ति साधकाः मुमुक्षवः, लोकगमनं चेत् कश्चित् देहः आवश्यकः। देहं विना लोकगमनं कश्चित् उपाधिः स्यादेव। अन्यथा जीवः केवलं परमाणुः इति केचनचित् मतं वर्तते, तदा स परमाणुः देहं विना गन्तुं शक्नुयात् इति तेषां सम्भवम्। अन्येषां येषां जीवः विभुः वर्तते, येषां मते स जीवः शरीरं विना अन्यलोकं गन्तुं न शक्नोति इति हेतोः शरीरम् अङ्गीकर्तव्यं। शरीरम् अङ्गीक्रियते चेत् इन्द्रियादिकम् अङ्गीकर्तव्यम्। अपि च तादृशलोकप्राप्तिः यदि मोक्षः तर्हि तस्यापि ग्रहणं कामपदेन कर्तव्यं भवति। तथापि अपरा काचित् युक्तिः वर्तते एतेषां मोक्षे अथवा मोक्षाख्यसुखे ग्रहणस्य। यत् सुखं नित्यं तन्मोक्षाख्यं। शास्त्रप्रामाण्यात् केषुचित् लोकेषु अथवा केषाञ्चित् लोकानाम् अवाप्तिरपि मोक्षः, अपि च तत्र स्थितिः नित्या। तथा प्रतिपादनेन तल्लोकानां नित्यत्वम् अथवा तादृशमोक्षस्य नित्यत्वम् इति हेतोः समोक्षः अपि परमः। कामः अनित्यः भवति, कर्मजन्यः भवति इति हेतोः कामः अथवा कामाख्यं सुखं परमः पुरुषार्थः न भवति। मोक्षश्च परमः भवति। तत्र हेतुः मोक्षः नित्यः। नित्यत्वमेव तस्य परमत्ववचने हेतुः, अन्यत् किमपि कारणं नास्ति। अतः मोक्षः परमः कुतः इति चेत् मोक्षः नित्यः वर्तते इति। मोक्षश्च कीदृशः? अद्वैतवेदान्तमते आनन्दस्वरूपः। आनन्दस्वरूपं च ब्रह्मणः, तस्मात् मोक्षः ब्रह्म इति एव अङ्गीकर्तव्यं भवति। यदि मोक्षः सुखं, सुखं च आनन्दः, आनन्दस्वरूपः मोक्षश्चेत् अवश्यं मोक्षः ब्रह्म इति अनिवार्यतया अङ्गीकर्तव्यं भवति। अन्यत्र मतेषु सर्वत्रापि प्रायः कुत्रचित् लोकगमनमेव मोक्षः। तथापि तेषामपि नित्यत्वं तत्शास्त्रानुकूल्यात् अङ्गीकुर्मः चेत् सोऽपि मोक्षः परमः एव इति एवं संक्षेपतः अमुं विषयम् उपस्थाप्य अहं वचनात् विरमामि। सर्वेभ्यो नमो नमः।
मन्या महाराज महोदय, अत्र मूलबोधपुरस्कारार्थं कश्चन पुरुषं प्रस्थापयामि। तत्र श्रुतिषु ब्रह्मानन्दस्वरूपम् इति भवता कथितम्। अयम् आनन्दः किल योगिनां नये संप्रज्ञातसमाधौ असंप्रज्ञातसमाधौ च लब्धम् बुद्धेऽधिकाररूपम्। अतएव ब्रह्मणि तावत् सच्चित् अनयोः एव प्रासङ्गिकता वर्तते। किन्तु आनन्दस्वरूपं यदि ब्रह्म स्यात् तर्हि योगिनां दर्शने यद्विप्रतम् असंप्रज्ञातसमाधौ धर्मेकसमाधौ तत्र आनन्दस्वरूपता लभते। तत्तत् महाभारतेषु एवंविधा आलोचना वर्तते। तर्हि मम अयं प्रश्नः, सच्चित् तत्र न अस्माकं भ्रान्तिः, किन्तु आनन्दविषये यदि बुद्धिगतः आनन्दः स्यात् तर्हि तस्य ब्रह्मणि एव कथम् आरोपो भवति इति मदीया काचन प्रार्थना वर्तते भवस्य कृते। योगी भवतां प्रश्नः मन्ये योगिनां नये बुद्धेः काचित् विशिष्टा वृत्तिरेव आनन्दः। अस्य च आनन्दस्य आरोपः ब्रह्मणि क्रियते इति ब्रह्मणः आनन्दस्वरूपत्वं। श्रुतिषु सत्यं ज्ञानम् अनन्तं ब्रह्म अथवा सच्चिदानन्द इत्यादि यत्र कुत्रापि आनन्दस्वरूपं वर्णितमस्ति, तत्र तत्पदस्य का गतिः? योगिनां यत् शास्त्रं वर्तते तत् श्रुतिविरोधः यदि स्यात् तर्हि योगिमतस्यैव व्याख्यानम् उचितं, न तु श्रुतिवचनस्य कथञ्चित् एकस्मिन् पदे लक्षणादिना त्यागः उचितः इति मम भाति। इति हेतोः अपि च बुद्धेः वृत्तिः यदि आनन्दः स्यात्, अहं न जानामि योगिनां नये बुद्धिः किं घटिता। यदि बुद्धिः सावयवद्रव्यं तर्हि वृत्तिरपि सावयवद्रव्यं, तस्मात् वृत्तेः नाशः भवितुमर्हति। तस्मात् तस्य का उपादेयता इति। अत्र प्रश्नान्तरम् अस्मिन् विषये प्रश्नान्तरं क्रियते। किं तावत् अद्वैतिभिः योगिनाम् एतत् मार्गदर्शनम् असुगुणं न वा? यदि असुगुणं स्यात् तर्हि स मार्गः परिहर्तव्यः। क्षम्यतां, प्रश्नः पुनः क्रियताम्। यदि तावत् योगिनाम् आनन्दस्वरूपता बुद्धेः यदि गृहीता स्यात् तर्हि अद्वैतिभिः किं योगमार्गः विनिर्णीतः? सम्पूर्णस्य योगमार्गस्य स्वीकारं तु योगिनः नैव कुर्वन्ति। यत्र यत्र अनुकूलं वर्तते तमेव अंशं स्वीकुर्वन्ति इति हेतोः विरोधपरिहारः सम्भवति। तर्हि असंप्रज्ञातसमाधौ तर्हि धर्ममेकसमाधौ आनन्दप्रतीतिः तस्य का गतिः भवति? योगिनां नये यद्वा व्याख्यानं भवतु, परन्तु यन्मम भाति आत्मानं विषयीकृत्य काचित् वृत्तिः उत्पन्ना, तत्र आत्मनः एव यथा सत्त्वं चित्तं तथैव आनन्दत्वमपि प्रतिबिम्बितं प्रतिफलितं वा भवति इति हेतोः तत्र आनन्दानुभवः भवति। अन्यथा केवलं वृत्तेः स्वयम् आनन्दजनकत्वं कुतः सिद्ध्यति? यदि आनन्दः चैतन्यांशः न स्यात्, केवलं जडस्य अंशः स्यात्, तर्हि जडानामपि पदार्थानाम् आनन्दोत्पत्तिः भवतु, चैतन्यस्य का आवश्यकता? एतत् सम्यक् भवति वा न वा इति न जाने, किन्तु शास्त्रस्य यथा परिपाटी यदि बुद्धौ आनन्दस्फुरणं योगिनाम् इष्टं
तत्तु परमागतिः इति न स्वीक्रियते। कारणं बुद्धिः तावत् प्राकृता भवति। यावत् पर्यन्तं प्रकृतेः उपरमः नास्ति तावत् पर्यन्तं नित्य शुद्ध बुद्ध मुक्त स्वरूपस्य आत्मनः स्वरूपबोधः न भवति। बुद्धिः जड़ा तत्र चितिच्छायापत्या बुद्धेः आनन्दस्वरूपत्वं स्फुरति। अतः सम्प्रज्ञात असम्प्रज्ञात इत्यादिकम् अग्रे गत्वा योगिनः निर्बीज समाधिपर्यन्तं गच्छन्ति। प्रायः अहं चिन्तयामि निर्बीज समाधौ तावत् बुद्धेः स्थितिः एव न स्यात्। यदि बुद्धिः अस्ति तर्हि मोक्षः न सिद्धः। कारणं बुद्धिः प्राकृता भवति। अत्रोच्यते। इदानीम् आह्वयामि डॉक्टर राकेश दासं महोदयं। तस्य विषयः वेदान्तदर्शनपरम्पराः तत्तत् प्रकरणग्रन्थाश्च। ते विवेकानन्दमहाविद्यालयस्य संस्कृतविभागे असिस्टेण्ट् प्रोफेसर् सन्ति। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयं तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। विषयः यः अस्ति तं विषयम् अनुरुध्य एव इदं मङ्गलाचरणं कृतं। विषयः वर्तते वेदान्तस्य आचार्यपरम्परा एवञ्च तत्तत् प्रकरणग्रन्थाः। तर्हि वेदान्तः केनचित् आधुनिकेन पुरुषेण उत्प्रेक्षितः इति तु न। भगवता स्वयमेव वेदान्तः उपदिष्टः। श्रुति लोकहितैषया श्रुति माध्यमेन वेदान्तः उपदिष्टः। कः तावत् वेदान्तस्य उपदेशकः इति चेत् एवं अद्वैत परंपरा अनुसृत्य एव अहं सामान्यतः वच्मि। यद्यपि वेदान्तस्य आचार्यपरंपरा इत्युक्ते बहूनि वेदान्तस्य प्रस्थानानि सन्ति। विशिष्टाद्वैत अद्वैत वल्लभ शुद्धाद्वैत भेद इत्यादिकम् अहं अद्वैत वेदान्तमेव आश्रित्य वदिष्यामि। तत्रापि अहं न जाने महाराजानां स्नेहवशात् ते आहूतवन्तः। अहं वेदान्तं किञ्चिदपि न जानामि, ईषदपि न जानामि। तथापि अयं विषयः दत्तः कथमपि वक्तुं चेष्टिष्ये। तत्र वेदांत परंपरायां तावत् दक्षिणामूर्तिः एव आदिमः आचार्यः इति स्वीकर्तव्यं। दक्षिणामूर्तिः शिवस्य किञ्चित् विशिष्टं रूपं, तस्य रूपस्य वर्णनम् एवमस्ति। कस्यचन तत्र हिमालयस्य सानुस्थिते कस्मिंश्चित् वटवृक्षतले, हिमालयस्य सानौ कश्चन महान् वटवृक्षः, तस्य वटवृक्षस्य तले कश्चन युवा उपविष्टः, अत्यन्तं युवा। कीदृशः सः इत्युक्ते तत्र वर्णनं क्रियते एवम्। एकेन हस्तेन सः एकं पुस्तकं धरति। एकं पुस्तकमस्ति एकस्मिन् हस्ते, अपरः हस्तः चिन्मुद्राबद्धः वर्तते। एवं ईषदुन्मीलितलोचनः, अल्पम् उन्मीलितमस्ति नयनं, नासाग्रबद्धदृष्टिः, अत्यन्तं युवा। तस्य नयनानि ईषदुन्मीलितानि, नयनानि इति बहुवचनप्रयोगः वर्तते। सः त्रिनयनः वर्तते सः। एवं शिरसि चंद्रकला शोभते। एवं दक्षिणामूर्तिः अत्यन्तं युवा। तर्हि शिष्याः शिशवः स्युः खलु,
युवा यदि गुरुः तर्हि शिष्याः बालकाः शिशवः स्युः, तो अत्र विपरीतं दृश्यते। कथमिति चेत् अत्यन्तं वृद्धाः तस्य शिष्याः, सः व्याख्यानं करोति। कथं व्याख्यानं करोति? किमपि न वदति, स तु समाधौ मग्नः अस्ति, चिन्मुद्राबद्धः, हस्ते पुस्तकं, नासाग्रबद्धदृष्टिः, ईषदुन्मीलितलोचनः, पुरतः शिष्याः उपविष्टाः सन्ति। तत्र वर्णनं क्रियते, चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा, गुरोस्तु मौनं व्याख्यानं, मौनमेव व्याख्यानं करोति। स तु सर्वसमर्थः वर्तते, अस्मादृशाः मूढाः न भवन्ति, तो उक्त्वा अपि छात्राणां बोधोदयः न भवति। अतः तस्य मौनं व्याख्यानं, शिष्याश्च छिन्नसंशयाः। एवं दक्षिणामूर्तिः एव आचार्यपरम्परायां प्रथमः इति स्वीकर्तव्यम्। अनन्तरं पश्यामः, तत्र उपनिषदः सन्ति। उपनिषदः नाम वेदानाम् अन्ताः। तत्र संहिताभागस्य अन्तभागः अथवा ब्राह्मणभागस्य अन्तभागः उपनिषत्पदेन उच्यते। उपनिषत्सु इदं वेदान्ततत्त्वं प्रतिपादितम्। उपनिषदां ऋषयः सन्ति। बहूनां ऋषीणां नामानि, तेषां तैः अधिगताः विद्याः, तेषां साधनपरिपाटी एतत् उपनिषत्सु एव वर्तते। तत्र केचन ऋषयः अत्यन्तं प्रबलाः सन्ति, प्रमुखाः। अत्यन्तप्रमुख ऋषिषु अवश्यमेव याज्ञवल्क्यः एकः। तस्य बहुधा ब्रह्मिष्ठः पुरुषः सः इति बहुधा तत्र उपनिषत्सु स्तुतिः क्रियते। अनन्तरम् अत्यन्तं विशिष्टः औपनिषदः ऋषिः भवति नचिकेतः। अनन्तरं तस्य गुरुः यमः। यमः अस्माकं तु भयकारकः भवति, मृत्युं ददाति, किन्तु स एव यमः यदा सन्तुष्टः भवति